नमस्कारः। सप्तमी कक्षायाः रुचिरा इति पाठ्यपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं प्रथमं पाठं पठामः। पाठस्य नाम अस्ति सुभाषितानि। अस्मिन् भागे पाठस्य अभ्यासभागं पश्यामः। प्रथमः अभ्यासः। सर्वान् श्लोकान् सस्वरं गायत। अहं वदामि, भवन्तः अनुवदन्तु। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितम् मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। सत्येन धार्यते पृथ्वी सत्येन तपते रविः सत्येन वाति वायुश्च सर्वं सत्ये प्रतिष्ठितम्। दाने तपसि शौर्ये च विज्ञाने विनये नये विस्मयो न हि कर्तव्यो बहुरत्ना वसुन्धरा। सद्भिरेव सहासीता सद्भिः कुर्वीत संगतिम्। सद्भिर्विवादं मैत्रीं च नासद्भिः किञ्चिदाचरेत्। धनधान्यप्रयोगेषु विद्यायाः संग्रहेषु च आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। क्षमा वशीकृतिर्लोके क्षमया किं न साध्यते। शान्तिखड्गः करे यस्य किं करिष्यति दुर्जनः। द्वितीयम् अभ्यासं पश्यामः। यथा योग्यं श्लोकांशान् मेलयत। पश्यन्तु, अत्र सुभाषितानाम् अंशाः दत्ताः सन्ति। ते कथं योजनीयाः इति इदानीं पश्यामः। अत्र क भागे प्रथमः श्लोकांशः अस्ति धनधान्यप्रयोगेषु इति। श्लोकस्य अग्रिमं वाक्यं किम् अस्ति, स्मरन्ति वा? पश्यन्तु, ख भागे एतस्य श्लोकस्य अंशः अस्ति विद्यायाः संग्रहेषु च, अर्थात् धनधान्यप्रयोगेषु विद्यायाः संग्रहेषु च इति योजनीयम्। अग्रिमः श्लोकांशः अस्ति विस्मयो न हि कर्तव्यः इति। किमर्थं विस्मयः न कर्तव्यः? यतो हि वसुन्धरायां विशिष्टजनाः सर्वत्र सन्ति। अधुना ख भागतः उचितं वाक्यं योजयित्वा वदामः। बहुरत्ना वसुन्धरा। अर्थात विस्मयो न हि कर्तव्यः बहुरत्ना वसुन्धरा इति योजनीयम्। अग्रे पश्यामः। सत्येन धार्यते पृथ्वी। इदानीं श्लोकं स्मृत्वा ख कोष्ठके अग्रिमभागः कः इति पश्यन्तु। उत्तरम् अस्ति सत्येन तपते रविः। अर्थात सत्येन धार्यते पृथ्वी सत्येन तपते रविः
इति योजनीयम्। अग्रिमं श्लोकांशं पश्यन्तु। सद्भिर्विवादं मैत्रीं च। ख भागे एतस्य श्लोकस्य अंशः अस्ति, स्मरन्तु। किम् अस्ति? आम् न सद्भिः किंचित आचरेत्, अर्थात सद्भिर्विवादं मैत्रीं च न सद्भिः किंचित आचरेत् इति योजनीयम्। अन्तिमं श्लोकांशं पश्यन्तु। आहारे व्यवहारे च। श्लोकं स्मृत्वा ख कोष्ठकेन सह योजयन्तु। त्यक्तलज्जः सुखी भवेत् इति, अर्थात आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत् इति योजनीयम्। तृतीयम् अभ्यासं पश्यामः। एकपदेन उत्तरता। क प्रश्नः अस्ति, पृथिव्यां कति रत्नानि? पाठस्य प्रथमं श्लोकं स्मरन्तु। पृथिव्यां 3 रत्नानि इति, अतः उत्तरम् अस्ति 3। ख प्रश्नः अस्ति, मूढैः कुत्र रत्नसंज्ञा विधीयते? पाठे एषः श्लोकः अस्ति, पश्यन्तु। मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते, अतः उत्तरं पाषाणखण्डेषु इति। ग प्रश्नः अस्ति, पृथिवी केन धार्यते? पाठस्य प्रथमे श्लोके एतस्य उत्तरम् अस्ति, पृथ्वी सत्येन धार्यते इति श्लोकः वदति, अतः अत्र लिखामः सत्येन। घ प्रश्नः अस्ति, कैः संगतिं कुर्वीत? पाठस्य चतुर्थश्लोके एतस्य उत्तरम् अस्ति, सद्भिः संगतिं कुर्वीत। सत्यम्, अतः उत्तरं सद्भिः इति। ङ प्रश्नः अस्ति, लोके वशीकृतिः का? पाठस्य अन्तिमं श्लोकं पश्यन्तु। क्षमा वशीकृतिः लोके इत्यस्ति किल, अतः उत्तरं लिखामः क्षमा इति। चतुर्थम् अभ्यासं पश्यामः। रेखाङ्कितपदानि अधिकृत्य प्रश्ननिर्माणं कुरुत। का वाक्यम् अस्ति, सत्येन वाति वायुः। अस्मिन् वाक्ये सत्येन इति शब्दः, सत्य इति अकारान्त नपुंसकलिङ्ग शब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति। तर्हि प्रश्नः अपि किम् इति सर्वनाम नपुंसकलिङ्ग शब्दस्य तृतीया विभक्तो भविष्यति। किं शब्दस्य तृतीया विभक्तेः एकवचने किं रूपं भवति? सत्यं केन इति रूपं भवति, अतः प्रश्नः भवति केन वाति वायुः इति। ख वाक्यम् अस्ति, सद्भिः एव सहासीत इति। पश्यन्तु, अस्मिन् वाक्ये सद्भिः इति शब्दः सत् इति तकारान्त पुंलिङ्ग शब्दस्य तृतीया विभक्तेः बहुवचनम् अस्ति। तर्हि प्रश्नः अपि तृतीया विभक्तौ बहुवचने भविष्यति। किम् इति शब्दस्य तृतीया विभक्तेः बहुवचने किं रूपं भवति? सत्यं कैः इति रूपं भवति, अतः प्रश्नः भवति कैः एव सहासीत इति। वाक्यम् अस्ति, वसुन्धरा बहुरत्ना भवति। अस्मिन् वाक्ये वसुन्धरा इति आकारान्त स्त्रीलिङ्ग शब्दः अस्ति, प्रथमा विभक्तौ एकवचने अस्ति, अतः प्रश्नः अपि प्रथमा विभक्तौ एकवचने भविष्यति। किम् इति शब्दस्य स्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने किं रूपं भवति? सत्यं का इति रूपं भवति, अतः प्रश्नः भवति का बहुरत्ना भवति इति। सम्प्रति अग्रिमं वाक्यं पश्यामः। घ वाक्यम् अस्ति, विद्यायाः संग्रहेषु त्यक्तलज्जः सुखी भवेत्। अस्मिन् वाक्ये विद्यायाः इति पदं विद्या इति आकारान्त स्त्रीलिङ्ग शब्दस्य षष्ठी विभक्तौ एकवचने अस्ति। तर्हि किम् इति सर्वनाम स्त्रीलिङ्ग शब्दस्य षष्ठी विभक्तेः एकवचनरूपम् आवश्यकम्। किं भवति? आम् कस्याः इति रूपं भवति, अतः प्रश्नः भवति कस्याः संग्रहेषु त्यक्तलज्जः सुखी भवेत् इति। अग्रिमं वाक्यं पठामः। ङ भागे वाक्यम् अस्ति, सद्भिः मैत्रीं कुर्वीत।
अस्मिन् वाक्ये मैत्रीम् इति पदम् ईकारान्त स्त्रीलिंग शब्दस्य द्वितीया विभक्तौ एकवचने अस्ति। अतः प्रश्नम् अपि किम् इति सर्वनाम स्त्रीलिंग शब्दस्य द्वितीया विभक्तौ एकवचने भविष्यति। किम् इति शब्दस्य स्त्रीलिंगे द्वितीया विभक्तौ एकवचने किं रूपं भवति? सत्यं काम इति रूपं भवति। अतः प्रश्नः भवति सद्भिः काम कुर्वीत, अथवा सामान्यतः एवम् अपि प्रश्नः भवति सद्भिः किं कुर्वीत इति। पञ्चमः अभ्यासः अस्ति प्रश्नानाम् उत्तराणि लिखत। क भागे प्रश्नः अस्ति कुत्र विस्मयः न कर्तव्यः। जानन्ति वा? पश्यन्तु, एतस्य प्रश्नस्य उत्तरं पाठस्य तृतीये श्लोके अस्ति। दाने तपसि शौर्ये च विज्ञाने विनये नये विस्मयः न हि कर्तव्यः। अर्थात दान विषये, तपस्यायां, पराक्रमे, ज्ञाने, नम्रतायां, नीतौ गर्वः न करणीयः। ख भागे प्रश्नः अस्ति पृथिव्यां त्रीणि रत्नानि कानि। पाठस्थं श्लोकं स्मरन्ति वा? पश्यन्तु, एतस्य प्रश्नस्य उत्तरं प्रथमे श्लोके अस्ति। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितम्। अर्थात अस्यां भूमौ त्रीणि अमूल्यानि वस्तूनि सन्ति, जलं, भोजनं, सुवचनानि इति। ग भागे प्रश्नः अस्ति त्यक्तलज्जः कुत्र सुखी भवेत्। पाठं पश्यन्तु, पाठे एषः श्लोकः अस्ति। धनधान्य प्रयोगेषु विद्यायाः संग्रहेषु च आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। अर्थात धनस्य, धान्यस्य च आदान प्रदाने, ज्ञानस्य अर्जने, भोजन ग्रहण समये तथा जनैः सह आचरणे यः संकोचं त्यजति सः सुखी भवति। षष्ठः अभ्यासः मञ्जूषातः पदानि चित्वा लिङ्गानुसारं लिखत। मञ्जूषायां यानि पदानि सन्ति तानि एकवारं पठामः। रत्नानि वसुन्धरा, सत्येन, सुखी, अन्नं, वह्निः, रविः, पृथ्वी, संगतिम्। प्रथमः शब्दः अस्ति रत्नानि। रत्नानि अन्ते आनि इति श्रूयते किल। सामान्यतः आनि इति नपुंसकलिङ्गपदानाम् अन्ते श्रूयते, यथा फलानि, पुस्तकानि, भवनानि इत्यादीनि पदानि। अत्र रत्न इति अकारान्त नपुंसकलिङ्ग शब्दः अस्ति। तस्य प्रथमा विभक्तेः बहुवचन रूपं भवति रत्नानि इति। तर्हि रत्नानि इति नपुंसकलिङ्ग शब्दः अस्ति। द्वितीयः शब्दः अस्ति वसुन्धरा इति। वसुन्धरा अत्र पदस्य अन्ते आ इति श्रूयते। आकारान्त स्त्रीलिंग शब्दानाम् अन्ते आ इति श्रूयते, यथा बालिका, महिला, पीठिका इत्यादीनि। वसुन्धरा इति आकारान्त स्त्रीलिंग शब्दः अस्ति। तृतीयः शब्दः अस्ति सत्येन इति। सत्येन अत्र अन्ते एन इति ध्वनिः श्रूयते। अकारान्त पुंलिंग शब्दे नपुंसकलिंग शब्दे च तृतीया विभक्तो एन, आभ्याम्, ऐः इति श्रूयते किल, यथा रामेण, हस्तेन, यानेन इत्यादीनि। सत्य इति अकारान्त नपुंसकलिंग शब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति सत्येन इति। सत्येन इति पदं नपुंसकलिंगम् अस्ति। चतुर्थः शब्दः अस्ति सुखी इति। सामान्यतः इ इति इकारान्त स्त्रीलिंग शब्देषु श्रूयते, किन्तु अवधानेन पश्यन्तु, सुखिन्, गुणिन्, मन्त्रिन् इति पुंलिंग शब्दानां प्रथमा विभक्तौ सुखी, गुणी, मन्त्री इति रूपाणि भवन्ति। पश्यन्तु, अत्रापि इ इति श्रूयते। अत्र सुखिन् इति नकारान्त पुंलिंग शब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, सुखी इति। अत्र सुखी इति पुंलिंग शब्दः अस्ति। पंचमः शब्दः अस्ति अन्नम्। अन्न इति अकारान्त नपुंसकलिंग शब्दः अस्ति। तस्य प्रथमा विभक्तेः एकवचनं भवति अन्नम् इति। अतः अन्नम् इति नपुंसकलिंग शब्दः अस्ति। षष्ठः शब्दः अस्ति वह्निः इति। इह इति स्त्रीलिंग शब्दानाम् अन्ते भवति, यथा मतिः, शक्तिः इत्यादि।
इह इति पुंलिंग शब्दानाम् अन्ते अपि भवति, यथा हरिः, रविः इत्यादि। एवमेव वह्नि इति इकारान्त पुंलिंग शब्दः अस्ति, तस्य प्रथमा विभक्तेः एकवचनं भवति वह्निः इति। सप्तमः शब्दः अस्ति रविः इति। रवि इत्यपि इकारान्त पुंलिंग शब्दः अस्ति, तस्य प्रथमा विभक्तेः एकवचनं भवति रविः इति। अष्टमः शब्दः अस्ति पृथ्वी इति। पृथ्वी इति इकारान्त स्त्रीलिंग शब्दः अस्ति, तस्य प्रथमा विभक्तेः एकवचनं भवति पृथ्वी इति। नवमः शब्दः अस्ति संगतिम् इति। संगतिम् अत्र इम् इति श्रूयते। शक्तिः, गतिः, भक्तिः इत्यादि स्त्रीलिंग शब्दानां द्वितीया विभक्तेः एकवचन रूपाणि सन्ति शक्तिं, भक्तिं, गतिम् इति। एवमेव संगति इति इकारान्त स्त्रीलिंग शब्दस्य द्वितीया विभक्तेः एकवचनं भवति संगतिम् इति। तर्हि संगतिम् इति स्त्रीलिंग शब्दः अस्ति। सप्तमः अभ्यासः अस्ति अधोलिखित पदेषु धातवः के सन्ति। प्रथमं पदम् अस्ति करोति। भवन्तः जानन्ति वा अस्मिन् पदे कः धातुः अस्ति? अस्मिन् पदे कृ धातुः वर्तते। एषः शब्दः लट् लकारस्य प्रथमपुरुषस्य एकवचने अस्ति। द्वितीयं पदं पठामः। द्वितीयं पदम् अस्ति पश्य इति। पश्य इति पदे दृश् धातुः अस्ति। एषः शब्दः दृश् धातोः लट् लकारस्य मध्यमपुरुषस्य एकवचने अस्ति। अधुना तृतीयं शब्दं पश्यन्तु। शब्दः अस्ति भवेत् इति। भवेत् इति पदे भूधातुः अस्ति। भवेत् इति भूधातोः विधिलिङ् लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति। अग्रिमं पदम् अस्ति तिष्ठति इति। पदेऽस्मिन् स्थ धातुः अस्ति। लट् लकारस्य प्रथमपुरुषस्य एकवचनरूपम् अस्ति। एतावता वयं प्रथमपाठस्य अभ्यासभागं पठितवन्तः। अग्रिमभागे पुनर्मिलामः।